श्रीयै नमः। श्रीमते नारायणाय नमः। अथर्वरगस्ये उत्तरखण्डे श्रीनारायणहृदयम्। हरिः ओम्। अस्य श्रीनारायणहृदयस्तोत्रमहामन्त्रस्य भार्गवऋषिः अनुष्टुप्-छन्दः। लक्ष्मीनारायणो देवता। नारायण प्रीत्यर्थे जपे विनियोगः। करन्यासः। नारायण परं ज्योतिरिति अंगुष्ठाभ्यां नमः। नारायण परं ब्रह्मेति तर्जनीभ्यां नमः। नारायण परो देव इति मध्यमाभ्यां नमः। नारायण परं धामेति अनामिकाभ्यां नमः। नारायण परो धर्म इति कनिष्ठिकाभ्यां नमः। विश्वं नारायण इति करतलकरपृष्ठाभ्यां नमः। अंगन्यासः। नारायण परं ज्योतिरिति हृदयाय नमः। नारायण परं ब्रह्मेति शिरसे स्वाहा। नारायण परो देव इति विशिखायै वौषट्। नारायण परं धामेति कवचाय हुम्। नारायण परो धर्म इति नेत्राभ्यां वौषट्। विश्वं नारायण इति अस्त्राय पट्। भूर्भुवस्वरोम् इति दिग्बन्धः। ध्यानम्। उद्यदादित्यसङ्काशम् पीतवासं चतुर्भुजम् शङ्खचक्रगदापाणिम् ध्यायेल्लक्ष्मीपतिं हरिम्। त्रैलोक्याधारचक्रम् तदुपरि कमटम् तत्र चानन्तभोगी। तन्मध्ये भूमिपद्माङ्कुशशिखरदल कर्णिकाभूतमेरुम्। तत्रत्यं शान्तमूर्तिं मणिमयमकुटम् कुण्डलोद्भासिताङ्गम् लक्ष्मीनारायणाख्यम् सरसिजनयनं सन्ततं चिन्तयामः। अस्य श्रीनारायणहृदयस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप्-छन्दः। नारायणो देवता। नारायण प्रीत्यर्थे जपे विनियोगः। ओम। नारायण परं ज्योतिरात्मा। नारायण परः। नारायण परं ब्रह्म। नारायण नमोऽस्तुते। नारायण परो देवो धाता। नारायण परः। नारायण परो धाता। नारायण नमोऽस्तुते। नारायण परं धाम ध्यानं। नारायण परः। नारायण परो धर्मो। नारायण नमोऽस्तुते। नारायण परो देवो विद्या। नारायण परः। विश्वं नारायण साक्षात्। नारायण नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः। जातो नारायणादिन्द्रो। नारायण नमोऽस्तुते। रविर्नारायणस्तेजः। चन्द्रो नारायणो महः। वह्निर्नारायणः साक्षात्। नारायण नमोऽस्तुते। नारायण उपास्यः स्यात्। गुरुर्नारायणः परः। नारायण परो बोधो। नारायण नमोऽस्तुते। नारायण फलं मुख्यं सिद्धिर्नारायण सुखम्। हरिर्नारायण शुद्धिः। नारायण नमोऽस्तुते।
निगमावेदितानन्त कल्याणगुणवारिधे नारायण नमस्तेऽस्तु नरकार्णवतारक जन्म मृत्युजरा व्याधिपारतन्त्यादिभिः सदा दोषैरस्पृष्टरूपाय नारायण नमोऽस्तु ते वेदशास्त्रार्थविज्ञान साध्यभक्त्येकगोचर नारायण नमस्तेऽस्तु मामुद्धर भवार्णवात् नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेऽस्तु मोक्षसाम्राज्यदायिने ब्रह्मस्तम्भपर्यन्तमखिलात्ममहाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तु ते पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेऽस्तु प्रलयोदकशायिने निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेऽस्तु त्वां विना नहि मे गतिः धर्मार्थकाममोक्षाख्यपुरुषार्थप्रदायिने नारायण नमस्तेऽस्तु पुनस्तेऽस्तु नमो नमः नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनम् नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्माया मोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय न मे त्वदन्यस्त्रातास्ति त्वदन्यं न हि दैवतम् त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम् यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो पापिनामहमेकाग्रो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये त्वयाहं नैव सृष्टश्चेत् न स्यात् तव दयालुता आमयो वा न सृष्टश्चेत् औषधस्य वृथोदयः पापसङ्घपरिश्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगतीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमतः परम् यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदम् लक्ष्मी हृदयकं स्तोत्रम्
यदि चैतद्विना कृतम् तत्सर्वम् निष्फलम् प्रोक्तम् लक्ष्मीः कृत्यति सर्वदा एतत्सङ्कलितम् स्तोत्रम् सर्वाभीष्टफलप्रदम् जपेत् सङ्कलितम् कृत्वा सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयम् आदौ जप्त्वा ततः परम् लक्ष्मीहृदयकम् स्तोत्रम् जपेन्नारायणम् पुनः पुनर्नारायणम् जप्त्वा पुनर्लक्ष्मीनुतिम् जपेत् तद्वद्दोमादिकम् कुर्यात् एतत् सङ्कलितम् शुभम् एवम् मध्ये द्विवारेण जपेत् सङ्कलितम् शुभम् लक्ष्मीहृदयके स्तोत्रे सर्वमन्यप्रकाशितम् सर्वान् कामानवाप्नोति आधिव्याधिभयम् हरेत् गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमम् शास्त्रम् प्रोक्तम् ब्रह्मादिभिः पुरा लक्ष्मीहृदय प्रोक्तेन विधिना साधयेत् सुधीः तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधीः यत्रैतत् पुस्तकम् तिष्ठेत् लक्ष्मीनारायणात्मकम् भूतपैशाचवेतालभयम् नैव तु सर्वदा भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयम् सर्वदा सर्वदा स्तुत्यम् गोपयेत् साधयेत् सुधीः गोपनात् साधना लोके धन्यो भवति तत्त्वतः धन्यो भवति तत्त्वतः इति अथर्वरहस्ये उत्तरभागे नारायणहृदयम् ध्यानम् हस्तद्वयेन कमले धारयन्तीं स्वलीलया हारनूपुरसंयुक्ताम् महालक्ष्मीम् विचिन्तयेत् कौशेयपीतवसनाम् अरविन्दनेत्राम् पद्मद्वयाभयवरोद्यतपद्महस्ताम् उद्यच्छतार्कसदृशाम् परमाङ्कसंस्थाम् ध्यायेत् विधीशनत पादयुगाम् जनित्रीम् श्रीलक्ष्म्यै कमलधारिण्यै सिंहवाहिन्यै स्वाहा पीतवस्त्रां सुवर्णाङ्गीं पद्महस्तद्वयान्विताम् लक्ष्मीं ध्यायेत् त्वेति मन्त्रेण स भवेत् पृथिवीपतिः मातुलुङ्गगदाकेटे पाणौ पात्रं च बिभ्रति वागलिङ्गं च मानं च बिभ्रति नृपमूर्धनि ॐ श्रीं ह्रीं ऐं वन्दे लक्ष्मीं परशिवमयीं शुद्धजाम्बूनदाभां तेजोरूपां कनकवसनां
सर्वभूषोज्ज्वलाङ्गीम् बीजापूरम् कनककलशम् हेमपद्मम् दधानाम् आद्याम् शक्तिम् सकलजननीम् सर्वमाङ्गल्ययुक्ताम् श्रीमत्सौभाग्यजननीम् स्तौमि लक्ष्मीम् सनातनीम् सर्वकामफलावाप्ति साधनैक सुखावहाम् स्मरामि नित्यम् देवेशि त्वया प्रेरितमानसः त्वदाज्ञाम् शिरसा धृत्वा भजामि परमेश्वरी समस्तसम्पत्सुखदाम् महाश्रियम् समस्तकल्याणकरीम् महाश्रियम् समस्तसौभाग्यकरीम् महाश्रियम् भजाम्यहम् ज्ञानकरीम् महाश्रियम् विज्ञानसम्पत्सुखदाम् महाश्रियम् विचित्रवाग्भूतिकरीम् मनोरमाम् अनन्तसौभाग्यसुखप्रदायिनीम् नमाम्यहम् भूतिकरीम् हरिप्रियाम् समस्तभूतान्तरसंस्थिता त्वम् समस्तभक्तेश्वरि विश्वरूपे तन्नास्ति यद्वद्व्यतिरिक्तवस्तु त्वत्पादपद्मम् प्रणमाम्यहम् श्रीः दारिद्र्यदुःखौगतमो निहन्त्रि त्वत्पादपद्मम् मयि सन्निधत्स्व दीनातिविच्छेदनहेतुभूतैः कृपाकटाक्षैरभिषिञ्च मां श्रीः विष्णुस्तुतिपराम् लक्ष्मीम् स्वर्णवर्णस्तुतिप्रियाम् वरदाभयदाम् देवीम् वन्दे त्वाम् कमलेक्षणे अम्ब प्रसीद करुणा परिपूर्णदृष्ट्या माम् त्वत्कृपाद्रविणगेहमिमम् कुरुष्व आलोकय प्रणतहृद्गतशोकहन्त्रि त्वत्पादपद्मयुगलम् प्रणमाम्यहम् श्रीः शान्त्यै नमोऽस्तु शरणागतरक्षणायै कान्त्यै नमोऽस्तु कमनीयगुणाश्रयायै शान्त्यै नमोऽस्तु दुरितक्षयकारणायै धात्र्यै नमोऽस्तु धनधान्य समृद्धिदायै शक्त्यै नमोऽस्तु शशिशेखर संस्थितायै रत्यै नमोऽस्तु रजनीकर सोदरायै भक्त्यै नमोऽस्तु भवसागर तारकायै मत्यै नमोऽस्तु मधुसूदन वल्लभायै लक्ष्म्यै नमोऽस्तु शुभलक्षणलक्षितायै सिद्ध्यै नमोऽस्तु सुरसिद्धसुपूजितायै धृत्यै नमोऽस्तु मम दुर्गतिभञ्जनायै गत्यै नमोऽस्तु वरसद्गतिदायकायै देव्यै नमोऽस्तु दिवि देवगणार्चितायै भूत्यै नमोऽस्तु भुवनार्तिविनाशकायै शान्त्यै नमोऽस्तु धरणीधरवल्लभायै पुष्ट्यै नमोऽस्तु पुरुष
सुतीव्रदारिद्र्यतमोपहन्त्र्यै नमोऽस्तु ते सर्वभयापहन्त्र्यै श्रीविष्णुवक्षस्थलसंस्थितायै नमो नमः सर्वविभूतिदायै जयतु जयतु लक्ष्मीः लक्षणालङ्कृताङ्गी जयतु जयतु पद्मा पद्मसद्माभिवन्द्या जयतु जयतु विद्या विष्णुवामाकसंस्था जयतु जयतु सम्यक् सर्वसम्पत्करा श्रीः जयतु जयतु देवी देवसङ्घाभिपूज्या जयतु जयतु भद्रा भार्गवी भाग्यरूपा जयतु जयतु नित्या निर्मलज्ञानवेद्या जयतु जयतु सत्या सर्वभूतान्तरस्था जयतु जयतु रम्या रत्नगर्भान्तरस्था जयतु जयतु शुद्धा शुद्धजाम्बूनदाभा जयतु जयतु कान्ता कान्तिमद्भासिताङ्गी जयतु जयतु शान्ता शीघ्रमागच्छ सौम्ये यस्याः कलायाः कमलोद्भवाद्या रुद्राश्च शक्रप्रमुखाश्च देवाः जीवन्ति सर्वेऽपि सशक्तयस्ते प्रभुत्वमाप्ताः परमायुषस्ते ॐ ह्रां ह्रीं आं यं दुं लं वं लिलेकनिटिले विधिर्मम लिपिं विसृज्यान्तरम् त्वया विलिखितव्यमेतदिति तत्फलप्राप्तये तदन्तिकफलस्फुटम् कमलवासिनि श्रीमां समर्पय समुद्रिकां सकलभाग्य संसूचिकाम् ॐ आं ईं ऐं ऐं कं लं रं कलयाते यथा देवी जीवन्ति सचराचराः तथा सम्पत्करी लक्ष्मी सर्वदा सम्प्रसीद मे यथा विष्णुर्ध्रुवं नित्यं स्वकलां सन्न्यवेशयत् तथैव स्वकलां लक्ष्मी मयि सम्यक् समर्पय सत्त्वसौख्यप्रदे देवी भक्तानामभयप्रदे अचलां कुरु यत्नेन कलां मयि निवेशिताम् मुदास्तां मत्फाले परमपदलक्ष्मीः स्फुटकला सदा वैकुण्ठश्रीः निवसतु कलाभे नयनयोः वसेत् सत्ये लोके मम
वचसि लक्ष्मीर्वरकला श्रियश्वेतद्वीपे निवसतु कला मे स्वकरयोः। ॐ घ्रां घ्रीं ग्रूं घ्रें घ्रैं ग्रों घ्रौं घ्रं ग्रह तावन्नित्यं ममाङ्गेषु क्षीराब्धौ श्रीकला वसेत् सूर्याचन्द्रमसौ यावत् तावल्लक्ष्मीपतिश्रियौ सर्वमङ्गलसम्पूर्णा सर्वैश्वर्यसमन्विता आद्यादिश्रीमहालक्ष्मीः त्वत्कला मयि तिष्ठतु। अज्ञानतिमिरं हन्तुं शुद्धज्ञानप्रकाशिका सर्वैश्वर्यप्रदाभेस्तु त्वत्कला मयि संस्थिता। अलक्ष्मीं हरतु क्षिप्रं तमः सूर्यप्रभायता विदनोतु मम श्रेयस्त्वत्कला मयि संस्थिता। ऐश्वर्यमङ्गलोत्पत्तिः त्वत्कलायां निधीयते मयि तस्मात् कृतार्थोऽस्मि पात्रमस्मि स्थितेस्तव। भवदावेश भाग्यार्हो भाग्यवानस्मि भार्गवी त्वत्प्रसादात् पवित्रोऽहं लोकमातर्नमोऽस्तु ते। पुनसि मां त्वत्करयैव यस्मात् अतः समागच्छ ममाग्रतस्त्वं परं पदं श्रीर्भव सुप्रसन्नः मय्यच्युतेन प्रविशादिलक्ष्मीः श्रीवैकुण्ठस्थिते लक्ष्मी समागच्छ ममाग्रतः नारायणेन सह मां कृपादृष्ट्यावलोकय। सत्यलोकस्थिते लक्ष्मी त्वं ममागच्छ सन्निधिं वासुदेवेन सहिता प्रसीद वरदा भव। श्वेतद्वीपस्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते विष्णुना सहिता देवी जगन्मातः प्रसीद मे। क्षीराम्बुधिस्थिते लक्ष्मी समागच्छ समाधवे त्वत्कृपादृष्टिसुधया सततं मां विलोकय। रत्नगर्भस्थिते लक्ष्मी परिपूर्णहिरण्मयी समागच्छ समागच्छ स्थित्वाशु पुरतो मम। स्थिरा भव महालक्ष्मी निश्चला भव निर्मले प्रसन्नकमले देवी प्रसन्नहृदया भव। श्रीधरे श्रीमहालक्ष्मी त्वदन्तस्थं महानिधिं शीघ्रमुद्धृत्य पुरतः प्रदर्शय समर्पय।
वसुन्धरे श्रीवसुदे वसुदोग्ध्रि कृपामयी त्वत्कुक्षिगत सर्वस्वं शीघ्रं मे सम्प्रदर्शय विष्णुप्रिये रत्नगर्भे समस्तफलदे शिवे त्वद्गर्भगत हेमानीं सम्प्रदर्शय दर्शय रसातलगते लक्ष्मी शीघ्रमागच्छ मे पुरः न जाने परमं रूपं मातर्मे सम्प्रदर्शय आविर्भवमनोवेगात् शीघ्रमागच्छ मे पुरः मा वत्स भैरिहेत्युक्त्वा कामं गौरिव रक्ष माम् देवि शीघ्रं ममागच्छ धरणीगर्भसंस्थिते मातस्त्वद्भृत्य भृत्योऽहं मृगये त्वां कुतूहलात् उत्तिष्ठ जागृहि मयि समुत्तिष्ठ सुजागृहि अक्षय्यान् हेमकलशान् सुवर्णेन सुपूरितान् निक्षेपान् मे समाकृष्य समुद्धृत्य ममाग्रतः समुन्नतानना भूत्वा सम्यग् देहि धरातलात् मत्सन्निधिं समागच्छ मदाहितकृपारसा प्रसीद श्रेयसां दोग्ध्रि लक्ष्मीर्मे नयनाग्रतः अत्रोपविश्य लक्ष्मी त्वं स्थिरा भव हिरण्मयी सुस्थिरा भव सम्प्रीत्या प्रसन्ना वरदा भव आनीतांस्तु त्वया देवी निधीन् वै सम्प्रदर्शय अद्य क्षणेन सहसा दत्त्वा संरक्ष मां सदा मयि तिष्ठ तथा नित्यं यथेन्द्रादिषु तिष्ठसि अभयं कुरु मे देवी महालक्ष्मी नमोऽस्तु ते समागच्छ महालक्ष्मी शुद्धजाम्बूनदस्थिते प्रसीद पुरतस्थित्वा प्रणतं मां विलोकय लक्ष्मीर्भुवङ्गता भासि यत्र यत्र हिरण्मयी तत्र तत्र स्थिता त्वं मे तव रूपं प्रदर्शय क्रीडन्ती बहुधा भूमौ परिपूर्णकृपामयी मम मूर्धनि ते हस्तम् अविलम्बितम् अर्पय फलभाग्योदये लक्ष्मी समस्तपुरवासिनी प्रसीद मे महालक्ष्मी परिपूर्ण मनोरथे अयोध्यादिषु सर्वेषु नगरेषु समास्थिते वैभवैर्विविधैः युक्तैः समागच्छ मुदान्विते समागच्छ समागच्छ ममाग्रे भव सुस्थिरा करुणारसनिष्यन्द नेत्रद्वयविलासिनी
सन्निधत्स्व महालक्ष्मी त्वत्पाणिं मम मस्तके करुणासुधया मां त्वमभिषिच्य स्थिरं कुरु सर्वराजगृहे लक्ष्मी समागच्छ बलान्विते स्थित्वा आशु पुरतो मेद्य प्रसादेन अभयं कुरु सादरं मस्तके हस्तं मम त्वं कृपया अर्पय सर्वराजस्थिते लक्ष्मी त्वत्कला मयि तिष्ठतु आद्यादि श्रीमहालक्ष्मी विष्णुवामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतम् प्रसीद मे महालक्ष्मी सुप्रसीद महाशिवे अचला भव सुप्रीता सुस्थिरा भव मद्गृहे यावत्तिष्ठति वेदाश्च यावच्चन्द्रदिवाकरो यावद्विष्णुश्च यावत्त्वं तावत् कुरु कृपां मयि चान्द्रीकला यथा शुक्ले वर्धते सा दिने दिने तथा दयाते मय्येव वर्धतामभिवर्धताम् यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह योगिनां हृदये नित्यं यथा तिष्ठसि विष्णुना तथा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह नारायणस्य हृदये भवति यथास्ते नारायणोऽपि तव हृत्कमले यदास्ते नारायणस्त्वमपि नित्यविभूय तथैव तौ तिष्ठतां हृदि ममापि दयान्वितौ श्रीः विज्ञानवृद्धिं हृदये कुरु श्रीः सौभाग्यवृद्धिं कुरु मे गृहे श्रीः दयासुवृष्टिं कुरुतां मयि श्रीः सुवर्णवृष्टिं कुरु मे करे श्रीः न मां त्यजेथाः श्रितकल्पवल्ली सद्भक्तिचिन्तामणि कामधेनो न मां त्यजेता भव सुप्रसन्ने गृहे कळत्रेषु च पुत्रवर्गे ॐ आद्यादिमाये त्वमजाण्डबीजम् त्वमेव साकार निराकृती त्वम् त्वया धृताश्चाब्ज भवाण्डसङ्घाः चित्रं चरित्रं तव देवि विष्णोः ब्रह्मरुद्रादयो देवाः वेदाश्चापि न शक्नुयुः महिमानं तव स्तोतुं मन्दोऽहं शक्नुयां कथम्
अम्ब त्वद्वत्सवाक्यानि सूक्तानि यानि च तानि स्वीकुरु सर्वज्ञे दयालुत्वेन सादरम् भवन्तं शरणं गत्वा कृतार्था स्युः पुरातनाः इति सञ्चिन्त्य मनसा त्वामहं शरणं व्रजे। अनन्ता नित्यसुखिनः त्वद्भक्तास्त्वत्परायणाः इति वेदप्रमाणाद्धि देवि त्वां शरणं व्रजे। तव प्रतिज्ञा मद्भक्ता न नश्यन्तीत्यपि क्वचित् इति सञ्चिन्त्य प्राणान् सन्धारयाम्यहम्। त्वदधीनः त्वहं मातः त्वत्कृपा मयि विद्यते यावत् सम्पूर्णकामः स्याम् तावद्देहि दयानिधे। क्षणमात्रं न शक्नोमि जीवितुं त्वत्कृपां विना न हि जीवन्ति जलजा जलं त्यक्त्वा जलाश्रयाः यथा हि पुत्रवात्सल्यात् जननी प्रस्फुटस्तनी वत्सं त्वरितम् आगत्य सम्प्रीणयति वत्सला। यदि स्यात् तव पुत्रोऽहं माता त्वं यदि मामकी दयापयोदरस्तन्यसुधाभिरभिषिञ्च माम्। मृग्यो न गुणलेशोऽपि मयि दोषैकमन्दिरे पांसूनां वृष्टिबिन्दूनां दोषाणां च न मे मतिः। पापिनाम् अहमेकाग्रो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव गोत्र जगत्त्रये। विधिनाहं न सृष्टश्चेत् न स्यात् तव दयालुता आमयो वा न सृष्टश्चेत् औषधस्य वृथोदयः। कृपामदग्रजा किं तेऽहं किं वा तदग्रजः विचार्य देहि मे वित्तं तव देवि दयानिधे। माता पिता त्वं गुरुसद्गतिश्रीः त्वमेव सज्जीवनहेतुभूता अन्यां न मन्ये जगदेकनाथे त्वामेव सर्वं मम देवि सत्यम्। ॐ घ्रां घ्रीं घ्रूं घ्रें घ्रैं घ्रौं घ्रं ग्रह हुं फट् कुरु कुरु स्वाहा। आद्यादिलक्ष्मीर्भव सुप्रसन्ना विशुद्धविज्ञान सुखैकदोग्ध्रि अज्ञानहन्त्री त्रिगुणातिरिक्ता प्रज्ञाननेत्री भव सुप्रसन्ना। अशेषवाग्जाड्यमलापहन्त्री नवं नवं सुष्ठु
सुवाक्यदायिनी ममैव जिह्वाग्रसुरङ्गवर्तिनी भव प्रसन्ना वदने च मे श्रीः समस्तसम्पत्सु विराजमाना समस्ततेजस्सु विभासमाना विष्णुप्रिये त्वं भव दीप्यमाना वाग्देवता मे वदने प्रसन्ना सर्वप्रदर्शे सकलार्थदे त्वं प्रभासुलावण्यदया प्रदोग्री सुवर्णदे त्वं सुमुखी भव श्रीः हिरण्मयी मे नयने प्रसन्ना सर्वार्थदा सर्वजगत्प्रसूतिः सर्वेश्वरी सर्वभयापहन्त्री सर्वोन्नता त्वं सुमुखी च नः श्रीः हिरण्मयी मे भव सुप्रसन्ना समस्तविघ्नौघ विनाशकारिणे समस्तभक्तोद्धरणे विचक्षणा अनन्तसम्मोद सुखप्रदायिनी हिरण्मयी मे नयने प्रसन्ना देवि प्रसीद दयनीयतमाय मह्यम् देवाधिनाथ भव देवगणादिवन्द्ये मातस्तथैव भव सन्निहिता दृशोर्मे पत्या समं मम मुखे भव सुप्रसन्ना मा वत्स भैरभयदानकरोऽर्पितस्ते मौरौ ममेति मयि दीनजनानुकम्पे मातः समर्पय मुदा करुणाकटाक्षम् माङ्गल्यबीजमिह नः सृज जन्म मातः ॐ श्रां श्रीं श्रूं श्रें श्रैं श्रौं श्रं श्रः कटाक्ष इह कामधु तव मनस्तु चिन्तामणिः करत्सुरतरुः सदा नवनिधिस्त्वमेवेन्दिरे भवेत्तव दयारसो रसरसायन चान्वहम् मुखं तव कलानिधिर्विविधवाञ्छितार्थप्रदम् यथा रसस्पर्शनतो यशोऽपि सुवर्णता स्यात् कमले तथा ते कटाक्षसंस्पर्शनतो जनानाम् अमङ्गलानामपि मङ्गलत्वम् देहीति नास्तीति वचः प्रवेशाद्भीतो रमे त्वां शरणं प्रपद्ये अतः सदास्मिन्नभयप्रदा त्वं सहैव पत्या मम सन्निधेः कल्पद्रुमेण मणिना सहिता सुरभ्या श्रीस्ते कलामयि रसेन रसायनेन आस्तामतो मम च धृक्करपाणिपादस्पृष्ट्या सुवर्णवपुषः स्थिरजङ्गमाः स्युः आद्यादिविष्णो स्थिरधर्मपत्नी त्वमम्ब
पत्या मम सन्निधेः आद्यादिलक्ष्मी त्वदनुग्रहेण पदे पदे मे निधिदर्शनं स्यात्। आद्यादिलक्ष्मी हृदयं पठेत्यः स राज्यलक्ष्मीम् अचलां तनोति। महादरिद्रोऽपि भवेत् धनाढ्यः तदन्वये श्रीः स्थिरतां प्रयाति। यस्य स्मरणमात्रेण तुष्टा स्याद् विष्णुवल्लभा तस्याभीष्टं ददात्याशु तं पालयति पुत्रवत्। इदं रहस्यं हृदयं सर्वकामफलप्रदम् जपः 5सहस्रं तु पुरश्चरणमुच्यते। त्रिकालम् एककालं वा नरो भक्तिसमन्वितः यः पठेत् शृणुयाद्वापि स याति परमां श्रियम्। महालक्ष्मीं समुद्दिश्य निशि भार्गववासरे इदं श्रीहृदयं जप्त्वा 5 वारं धनी भवेत्। अनेन हृदयेनान्नं गर्भिण्या अभिमन्त्रितं ददाति तत्कुले पुत्रो जायते श्रीपतिः स्वयं। नरेणाप्यथवा नार्या लक्ष्मी हृदयमन्त्रिते जले पीते च तद्वंशे मन्दभाग्यो न जायते। य आश्वयुग्मासि च शुक्लपक्षे रमोत्सवे सन्निहिते च भक्त्या पठेत्तथैकोत्तरवारवृद्ध्या लभेत सौवर्णमयीं सुवृष्टिम्। य एकभक्त्यान्वहमेकवर्षं विशुद्धदीः 70 वारजापि समन्दभाग्योऽपि रमाकटाक्षात् भवेत् सहस्राक्ष शताधिकश्रीः। श्रीशाङ्घ्रिभक्तिं हरिदासदास्यम् प्रसन्नमन्त्रार्थ दृढैकनिष्ठां गुरोः स्मृतिं निर्मलबोधबुद्धिं प्रदेहि मातः परमं पदं श्रीः। पृथिवीपतित्वं पुरुषोत्तमत्वं विभूतिवासं विविधार्थसिद्धिं सम्पूर्णकीर्तिं बहुवर्षभोगं प्रदेहि मे लक्ष्मी पुनः पुनस्त्वं। वादार्थसिद्धिं बहुलोकवश्यं वयस्थिरत्वं ललनासुभोगं पात्रादिलब्धिं सकलार्थसिद्धिं प्रदेहि मे भार्गवी जन्म जन्मनि। सुवर्णवृद्धिं कुरु मे गृहे श्रीः सुधान्यवृद्धिं कुरु मे गृहे श्रीः कल्याणवृद्धिं कुरु मे गृहे श्रीः विभूतिवृद्धिं कुरु मे गृहे श्रीः। ॐ यं हं कं लं वं श्रीं ध्यायेल्लक्ष्मीं प्रहसितमुखीं कोटिबालार्कभासां विद्युद्वर्णाम्बरवरधरां भूषितां
भूषणाढ्याम् सुशोभाम् बीजापुरम् सरसिजयुगम् बिभ्रतीम् स्वर्णपात्रम् भद्रायुक्ताम् मुहुरभयदा मह्यमय्यच्युतश्री इति अथर्वरहस्ये उत्तरभागे आद्यादिश्री महालक्ष्मी हृदयस्तोत्रम्।